स्वागतम् अत्र भवताम् विद्यानाथस्य उपमालक्षणे भिन्नेन इति यत् पदं प्रयुक्तं तस्य खण्डनम् अप्पयदीक्षितेन कथं कृतम् इति विचारितम्। सम्प्रति धर्मतः इति पदं यत् प्रयुक्तं विद्यानाथेन उपमालक्षणे तस्य खण्डनं कथम् अप्पयदीक्षितेन कृतम् इति अद्य विचार्यते। अप्पयदीक्षितः लिखति श्लेषव्यावृत्त्यर्थम् श्लेषस्य व्यावृत्तये धर्मतः इति विशेषणं यत् प्रयुक्तं तदपि अयुक्तं वर्तते। युक्तियुक्तं तदपि नास्ति। भवन्तः स्मर्तुं शक्नुवन्ति यद् विद्यानाथेन उक्तं यत् धर्मतः यत् सादृश्यं तदेव उपमा भवति। धर्मतः सम्मतं यत् भवति उपमानं तेन साधर्म्यं साम्यं वा उपमा उक्तम्। श्लेषालङ्कारे किं भवति धर्मतः साम्यं न भवति। धर्म शब्देन हि अत्र गुणः गृहीतः एवं च क्रिया गृहीता भवति। यदि उपमानोपमेययोः गुणरूपः क्रियारूपः वा साधारणः धर्मः भवति तदैव तत्प्रयोज्यं सादृश्यम् उपमा इति वक्तुं शक्यते। किन्तु श्लेषालङ्कारः यः वर्तते यथा विद्यानाथेन प्रतिपादितं सकलकलं पुरम् एतत् जातं सुधांशुबिम्बमिव इदं पूर्वमपि व्याख्यातम्। अत्र पुरं वर्तते किञ्चित् नगरं वर्तते। तन्नगरं कीदृशं वर्तते तो सुधांशुबिम्बम् इव चन्द्रबिम्बम् इव नगरम् अस्ति। अत्र चन्द्रबिम्बेन सुधांशुबिम्बेन पुरे नगरे सादृश्यं वर्ण्यते। इव शब्दः सादृश्यबोधकः। किन्तु अत्र पुरे सुधांशुबिम्बे च कश्चिदपि गुणरूपः क्रियारूपः वा साधारणधर्मः नास्ति। सकलकलम् इति यः शब्दः वर्तते स एव सामान्यरूपेण प्रतीयते। किन्तु चन्द्रपक्षे अत्र कलानां साकल्यं प्रतीयते। पूर्वपक्षे तु कलकलेन साहित्यं कलकलेन युक्तता कलकल संबंधः प्रतीयते। अर्थः भिन्न भिन्नः वर्तते। अतः अत्र एतादृशे स्थले सकलकलम् इत्यत्र इत्यादौ श्लेषालङ्कारः स्वीक्रियते। अत्र धर्मतः साम्यं नास्ति। अतः
श्लेषालंकारे लक्षणस्य अतिव्याप्तिः न स्यात् एतदर्थं विद्यानाथेन धर्मतः इति विशेषणं दत्तं। धर्मतः साम्यं भवेत्। केनचित् गुणेन कयाचित् क्रियया वा साम्यं भवेत् इति। अप्पै दीक्षितः वदति एतद् विशेषणम् अपि अयुक्तं वर्तते। कथं? तत्र तत्र कुत्र श्लेषे श्लेषवाक्यं किं वर्तते? सकलकलं पुरम् एतत् जातं सुधांशुबिम्बमिव इति वाक्यम् अस्ति, श्लेषवाक्यम्। अत्र केवलं शब्दसाम्यं नास्ति। इव शब्देन शब्दसाम्यमेव केवलं चन्द्रबिम्बपुरयोः नोच्यते, अपितु गुणसाम्यम् अपि वर्तते। किन्तु गुणसाम्यम् अपि अस्ति। तत्र न केवलं शब्दमात्रसाम्यम् इवेन इव शब्देन उच्यते बोध्यते, किन्तु गुणसाम्यम् अपि वर्तते। इति इति शब्दः हेतो वर्तते। तस्मात् कारणात् धर्मतः इति विशेषणस्य दानेपि श्लेषस्य यः श्लेषः विद्यानाथेन अभिमतः तस्य श्लेषस्य व्यावृत्तिः न भवति। व्यावृत्तिः न जायते। अतः श्लेषव्यावृत्तये धर्मतः इति विशेषणस्य प्रयोगः व्यर्थः वर्तते। चित्रमीमांसायां क्वचित् तदव्यावृत्तेः इत्यस्य स्थाने तद्व्यावृत्तेः इति लभ्यते। तर्हि अस्य अर्थः भवति यत् सकलकलम् इत्यत्र तस्याः उपमायाः व्यावृत्तेः अर्थात् उपमायाः व्यावृत्तिः भवति। तत्पदेन अत्र उपमा ग्राह्या। तो सकलकलं पुरमेतज्जातं सुधांशुबिम्बमिव, अत्र गुणसाम्यमपि भवति। अतः अत्र उपमा वर्तते। अतः अत्रापि उपमायाः लक्षणं गच्छेत्, तथा प्रयत्नः विधेयः। एवं अत्र उपमालक्षणस्य अव्याप्तिः स्यात्। अत्र तु उपमा अस्ति, गुणसाम्यम् अपि वर्तते। सुधा टीकायां या टीका वर्तते तदनुसारेण तदव्यावृत्तेः इति पाठः प्रतीयते। तदा अर्थः भवति तस्य श्लेषस्य अव्यावृत्तेः। धर्मतः इति कथनेन गुणसाम्यस्यापि यत्र वर्तमानत्वात्, तो धर्मतः इति कथने सत्यपि श्लेषस्य व्यावृत्तिः न भवति। श्लेषस्य उदाहरणे उपमायाः लक्षणं गच्छति इत्यर्थः। और यदा तु तद्व्यावृत्तेः इति क्रियते तदा तत्पदेन उपमा ग्राह्या, उपमायां लक्षणं न गच्छति। यदि एवं उच्यते तदा। इत्थं
धर्मतः इति पदम न प्रयोज्यम्। पुनः अग्रे पूर्वपक्षः उपस्थाप्यते। ननु पुरे सकलकलत्वं सकल कलकल शब्द साहित्यम सुधांशु बिंबे कला साकल्यम इति न एकः अनुगतः गुणः लभ्यते। एषा पंक्तिः चित्रमीमांसायाः मूलं वर्तते। पूर्वपक्षः भवति विद्यानाथ पक्षतः कश्चित् एवं वक्तुं शक्नोति यत् सकलकलम् इति पदस्य अर्थद्वयं भवति। कलकलैः सहितं कलकल शब्दैः सहितं एवं च सकलाः कलाः यस्मिन् अस्ति तत् सकलकलम्। तर्हि सकलकलत्वनामकः यः धर्मः वर्तते वस्तुतः तो अर्थः भिन्नः वर्तते। अतः कलकल शब्द साहित्यम कलकल रूपः यः शब्दः तस्य साहित्यम संबंधः पुरे वर्तते। पुरे कोलाहलः भवति। तो यदा कोलाहलः भवति तदैव केनचित् उक्तं सकलकलं पुरं वर्तते। चंद्रबिंबे च कलानां साकल्यं वर्तते। सकलाः कलाः सन्ति कलानां पूर्णता वर्तते। एवं सकलकलत्वम् अत्र कलकल साहित्यम् अस्ति एवं कला साकल्यं वर्तते। तो पूरे तु कलकल शब्द साहित्यम् अस्ति। सुधांशु बिंबे तु कला साकल्यं कलायाः संपूर्णता वर्तते। इति इस एवं प्रकारेण पूरे एवं चंद्रबिंबे कश्चनापि एकः अनुगतः धर्मः साधारणः धर्मः न लभ्यते। अतः अत्र इव पदस्य प्रयोगे सत्यपि उपमा नास्ति अपितु श्लेषः एव अत्र मन्यते इति विद्यानाथस्य मतं साधयितुं शक्यते। तर्हि उत्तरपक्षः वदति विद्यानाथेन विद्यानाथपक्षतः यदिदम् उक्तं तस्य खंडनाय अप्पय्य दीक्षितेन अग्रिमा पंक्तिः लिख्यते मा एवं एवं न वाच्यम्। विद्यानाथ पक्षतः एवं न वक्तव्यम्। यतोहि अत्र धर्म साधारण्यम् अस्ति। यद्यपि कलकल शब्द साहित्यम् कलानां साकल्यं च इति भिन्नौ द्वौ अर्थौ स्तः तथापि सकलकल शब्दे श्लेषः वर्तते द्व्यर्थबोधकता वर्तते। तो सकल कल शब्देनैव कलकल शब्द साहित्यम अपि उच्यते एवं कला साकल्यम अपि उच्यते। तो यत्र एकेन शब्देन द्वयोः अर्थयोः बोधः भवति तत्र द्वयोः अर्थयोः भेदे सत्यपि अभेदः आलंकारिकैः स्वीक्रियते। यतः वैयाकरण मते शब्देन यः अर्थः बोध्यते तत्र बोधे शब्दोपि प्रकारतया भाषते। घट शब्देन यदि घटस्य उपस्थितिः भवति
तर्हि तस्याम् उपस्थितौ यथा घटत्वं प्रकार रूपेण भाषते विशेषण रूपेण भाषते तथैव सकल कल शब्द तथैव घट शब्दोपि भाषते। तो एवं विशेषण शब्द रूप विशेषणस्य एकत्वेन द्वयोः भिन्नयोः अपि अर्थयोः अभेदः आलंकारिकैः स्वीक्रियते। एतत् वाक्यपदीये उक्तं वर्तते यत् न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। अतः कलकल शब्द साहित्यम कलाशाकल्यम च इति उभौ अर्थौ वस्तुतः एक एव अर्थः। भेदेपि अभेद स्वीकारस्य हेतुः वर्तते यत्र श्लेषः। तेन कलकल शब्द साहित्या भिन्नं कलाशाकल्यम अथवा कलाशाकल्या भिन्नं कलकल शब्द साहित्यम अयम अभिन्नः धर्मः उभयोः भवति पुरेपि भवति एवं च सुधांशु बिंबेपि भवति। एवं वक्तुं शक्यते कलासाकल्येन अभिन्नं कलकल शब्द साहित्यं पुरे वर्तते तथैव कलकल शब्द साहित्येन अभिन्नं कलासाकल्यं सुधांशु बिंबे अस्ति चंद्रे अस्ति। तदेव उच्यते मा एवं श्लेष भित्तिकः। श्लेषः वर्तते भित्तिः आधारः अर्थात कारणं यस्य स श्लेष भित्तिकः जः भवति अभेदाध्यवसायः। द्वयोः अपि अर्थयोः अभेदस्य निश्चयः। स अध्यवसायः एव मूलं वर्तते यस्याः तया अतिशयोक्त्या धर्म साधारण्यस्य लाभात्। द्वयोः धर्मयोः साधारण्यम् अत्र लभ्यते। कलकल शब्द साहित्य कला साकल्य रूपयोः धर्मयोः साधारण्यस्य लाभात् अत्रापि उपमा एव वर्तते इति अप्पय दीक्षितः वदति। अतिशयोक्तिः या भवति तत्र भेदेपि अभेदः मन्यते। अतएव उक्तं भेदेपि अभेदः इति एवं रूपा जा अतिशयोक्तिः वर्तते। तया द्वयोः धर्मयोः साधारण्यस्य लाभः अत्र भवति। तस्मात् अत्र उपमा वर्तते न तु श्लेषः। अतः उपमा अत्र संग्राह्या वर्तते। धर्मतः इति कथनेन अत्र श्लेषस्य व्यावृत्तिः न भवति, श्लेषः नास्ति इति अग्रे अपि विस्तरेण विचारयिष्यति अप्पय दीक्षितः। पुनः विद्यानाथ पक्षतः एवं वक्तुं शक्यते यत् अत्र उपमाने पुरे उपमेये च वस्तुतः धर्मस्य अनुगमेन मुख्यं साधारण्यं नास्ति। वस्तुतः अत्र द्वयोः धर्मयोः
अभेदः स्वीकृतः। तो अभेदेन द्वयोः साधारण्यं प्रतिपादितं, तो मुख्यं साधारण्यं नास्ति यत्र, अतः उपमालंकारः न भवति। मुख्यं साधारण्यं कुत्र भवति? यथा यत्र श्लेषः न भवति चंद्र इव मुखम् आह्लादकम्, अत्र आह्लादकत्वं चंद्रे मुखे च भवति, अतः आह्लादकत्वरूपस्य धर्मस्य मुख्यं साधारण्यं वर्तते, न तु काल्पनिकं साधारण्यं वर्तते, यथा श्लेषभित्तिकया श्लेषभित्तिकः जः अभेदाध्यवसायः तन्मूलया अतिशयोक्त्या कलकल शब्द साहित्य कला साकल्ययोः यत् साधारण्यं स्वीकृतं तत्तु गौणं साधारण्यं वर्तते। धर्मस्य यत्र मुख्यरूपेण साधारण्यं भवति तत्रैव उपमालंकारः भवति इति विद्यानाथ पक्षतः वक्तुं शक्यते। तदेव उच्यते न हि उपमानोपमेययोः अनुगत्या धर्मस्य मुख्य साधारण्ये एव उपमालंकारः। अयं नियमः नास्ति धर्मस्य यत्र मुख्यं साधारण्यं भवति उपमानोपमेययोः तत्रैव उपमालंकारः भवति इति नियमः नास्ति। अतः अप्पय्य दीक्षितेन रघुवंशस्य पद्यमेकम् उदाह्रियते, यत्र धर्मस्य मुख्यं साधारण्यं नास्ति तथापि तत्र उपमा मन्यते। इंदुमत्याः स्वयंवरे पाण्ड्यदेशस्य राजा आगतः, स स्वस्कन्धे हारं धृतवान्, तो तस्य स्कन्धात् हारः लम्बमानः आसीत्। एवं च तस्य शरीरे हरिचन्दनद्रवस्य लेपः आसीत्। हरिचन्दनेन अङ्गरागः तेन कृतः आसीत्। हरिचन्दनं नाम भवति हरेः इन्द्रस्य प्रियं चन्दनम्। हरिचन्दन नामकः देवतरुः वर्तते स्वर्गे, स इन्द्रस्य प्रियः वर्तते, तस्य द्रवेण स्वशरीरं स लिम्पति, अतः हरिचन्दनं वर्तते। तो हरिचन्दन नामकः तरुः पृथिव्यामपि संभवति, अथवा एतादृशः प्रतापी राजा अयं वर्तते पाण्ड्यदेशस्य, स्वर्गं गच्छति, अतः हरिचन्दनस्य द्रवः तेनोपलब्धः, अतः तेनैव अथवा इन्द्रः अस्मिन् तथा प्रीतः वर्तते यत् हरिचन्दनम् अस्मै दत्तवान्। हरिचन्दनवृक्षः तस्य उद्याने भवति। एवं प्रतापी राजा अयं वर्तते। उक्तं वर्तते पंचैते देवतरवः मंदारः पारिजातकः संतानः कल्पवृक्षश्च पुंसिवा हरिचन्दनम्। इदम् अमरकोशे उक्तम् अस्ति। हरिशब्दः अत्र इन्द्रबोधकः। अस्तु प्रस्तुते एवं वर्तते। तो पाण्ड्यदेशस्य राजा यः वर्तते तेन हारः धृतः। स हारः तस्य स्कन्धात् अधः लम्बमानः वर्तते।
एवं तस्य शरीरं सम्पूर्णं हरिचन्दनद्रवेण लिप्तं वर्तते। तदा कालिदासः वदति, स विशालकायः अस्ति राजा, स अद्रिराजः इव प्रतीयते, हिमालयः इव प्रतीयते। कीदृशः हिमालयः? तो यस्मात् निर्झराः पतन्ति। तो निर्झरस्य उद्गारः, निर्झराणाम् उद्गारः निःसरणं यस्मात् भवति, स ज हिमालयः। एवं कः हिमालयः? तब बालातपरक्तसानुः। बालातपः यः भवति प्रभातकालिकः आतपः सूर्यकिरणः, तेन रक्तं वर्तते सानु प्रस्थः श्रृंगम अथवा श्रृंगादिकं यस्य सः। तो यह हिमालयः बालातपेन रक्तः वर्तते। एवं पतद्भिः निर्झरैः युक्तः वर्तते यह हिमालयः। स इव अयं राजा पाण्ड्यः, पाण्ड्यदेशस्य राजा प्रतीयते। श्लोकः वर्तते, पाण्ड्योऽयमंसार्पितलम्बहारः क्लिप्ताङ्गरागो हरिचन्दनेन आभाति बाला तपरक्तसानुः सनिर्झरोद्गारैवाद्रिराजः। आभाति कहत अयम पांड्यः, पांड्य देशस्य अयम राजा कीदृशः स? तो अंसार पितलम्बहारः, अंसे अंशयोः वा अर्पितः धृतः लम्बः दीर्घः हारः येन सः। एवं हरिचन्दनेन क्लिप्तः कल्पितः कृतः अंगरागः अंगरञ्जनं येन सः राजा अद्रिराजः इव आभाति। कीदृशः अद्रिराजः? तो सनिर्झरोद्गारः, निर्झराणाम् उद्गारैः निःसरणैः सह, अर्थात निर्झर युक्तः यः हिमालयः। एवं बालात् तपरक्तसानुः यः हिमालयः, बालातपेन रक्तानि सानूनि शृंगानि शिखराणि प्रदेशाः यस्य सः इव भाति। अप्पय्यि दीक्षितः वदति, अत्र अद्रिराजः उपमानं वर्तते। पाण्ड्यदेशीयः राजा उपमेयः अस्ति। तो हिमालयस्य सादृश्यम् अत्र इव पदेन बोध्यते। यदि अत्र साधारण धर्मः अन्विष्यते तर्हि मुख्यः साधारण धर्मः अत्र न संभवति। यतो हि पाण्ड्ये राजनि लम्बमानः हारः अस्ति, स्कन्धदेशात् लम्बमानः हारः अस्ति। एवं हरिचन्दनेन कल्पितः अंगरागः वर्तते। किंतु हिमालये निर्झरः वर्तते, हारः नास्ति, तत्र निर्झरः वर्तते। एवं बालातपः तत्र वर्तते, बालातपेन रक्तानि शानूनि तस्य सन्ति। तर्हि वर्णनीयस्य राज्ञः उपमेयस्य सम्बन्धः हरिचन्दनेन अस्ति एवं हारेण वर्तते। हिमालयस्य च सम्बन्धः बालातपेन वर्तते, निर्झरैश्च वर्तते। तर्हि कुत्र साधारण धर्मः नास्ति।
तथापि अत्र उपमा मन्यते, यतो हि उपमायां साधारण धर्मः यः भवति सोऽनेक प्रकारकः भवति। तत्र एकः वर्तते साधारण धर्मः बिंब प्रतिबिंब भावापन्नः। यत्र साधारण धर्मः वस्तुतः भिन्नः भवति, किंतु त्वयो किंतु भिन्नयोः धर्मयोः तत्र बिंब प्रतिबिंब भावः कल्प्यते। प्रस्तुतं यत् भवति तत् बिंब शब्देन उच्यते, अप्रस्तुतं यत् भवति तत् प्रतिबिंब शब्देन उच्यते इति ध्येयम्। अत्र प्रस्तुतः वर्तते राजा पाण्ड्यः, तत्र हारः यः वर्तते स वर्णनीयः अस्ति। अतः हारः बिंबं वर्तते और तस्य प्रतिबिंबं, हारस्य प्रतिबिंबं कः अस्ति तो निर्झरः अस्ति। अर्थात निर्झर हारयोः आकृत्या स्वच्छता गुणेन च सादृश्यं वर्तते। तो पूर्वं हारः वर्तते बिंबं, निर्झरः वर्तते प्रतिबिंबम्। अतः द्वयोः सादृश्यवशात् अभेदः कल्पितः भवति। आकारस्य सादृश्यं वर्तते द्वयोः, दीर्घता तथैव वर्तते, स्वच्छता वर्तते। तर्हि आलंकारिकानां सिद्धान्तः वर्तते हारः अस्ति बिंबं, निर्झरः अस्ति प्रतिबिंबम्, अतः द्वयोः मध्ये बिंब प्रतिबिंब भावः वर्तते। अर्थात हार सदृशः भवति निर्झर। अतः बिंब प्रतिबिंब भावापन्नः अत्र वर्तते साधारण धर्मः। बिंब प्रतिबिंब भाव संबंधेन अर्थात सादृश्येन अत्र हार निर्झरयोः अभेदः कल्प्यते। तथैव हरिचंदनम वर्तते वर्णनीये राजनी। हरिचंदन तुल्यम एव भवति बालातपः। तो हरिचंदनम बिंबम वर्तते वर्णनीयत्वात्, बालातपः यः वर्तते स प्रतिबिंबम भवति। अर्थात हरिचंदन सदृशः भवति बालातपः। रक्तत्वम् उभयो भवति एवं रक्तत्वेन हरिचंदन बालातपयोः अभेदः स्वीक्रियते। एवमेव हारनिर्झरयोः आकृति स्वच्छतादि गुणेन सादृश्येन अभेदः कल्प्यते। तर्हि अत्र मुख्यं साधारण्यं नास्ति। हारनिर्झरयोः एवं हरिचंदन बालातपयोः मुख्यं साधारण्यं नास्ति, अपितु बिंब प्रतिबिंब भावेन सादृश्यवशात् कल्पितः यः अभेदः वर्तते तस्मात् साधारण्यम् अस्ति। अर्थात हारा भिन्न निर्झरः अद्रिराजे वर्तते, निर्झरा भिन्नः हारः राजनी वर्तते। एवं बालातपा भिन्नः भिन्नं बालातपा भिन्नं हरिचंदनम राजनी वर्तते, हरिचंदना भिन्नः बालातपः सूर्य बालातपः अद्रिराजे वर्तते। अतः विद्यानाथ पक्षतः एवं न वक्तुं शक्यते यत् उपमानोपमेयोः यत्र
धर्मस्य मुख्यं साधारण्यं भवति न तु काल्पनिकं तत्रैव उपमालङ्कारः भवति इति वक्तुं न शक्यते। तथा सति यत्र बिम्बप्रतिबिम्बभावापन्नः धर्मः कल्पितः कल्पितसाधारण्यः भवति तत्र उपमालक्षणस्य अव्याप्तिः स्यात्। एवं यथा पाण्ड्योयमंसार्पितकण्ठहारः इत्यत्र यथा बिम्बप्रतिबिम्बभावापन्नयोः हरिचन्दन बालातपयोः हारनिर्झरयोः काल्पनिकं साधारण्यं वर्तते। सादृश्यवशात् साधारण्यं कल्पितम् अस्ति अभेदः कल्पितः वर्तते। तथैव सकलकलं पुरमेतज्जातम् इत्यत्रापि श्लेषवशात् कलकल शब्द साहित्यस्य एवं कलासाकल्यस्य इति द्वयोः अर्थयोः अभेदः कल्पितः वर्तते। द्वयोः अर्थयोः साधारण्यं कल्पितं वर्तते अतः तत्रापि उपमा स्वीकरणीया इति अप्पै दीक्षितस्य पक्षः वर्तते। एवं धर्मतः इति यदुक्तं तस्य कथनस्य खण्डनम् अनेन एवं क्रियते यत् धर्मतः इति कथनेपि सकलकलम् इत्यत्र गुणसाम्यस्यापि श्लेषभित्तिका भेदाध्यवसायेन अथवा श्लेषभित्तिका भेदाध्यवसाय मूलया अतिशयोक्त्या द्वयोः धर्मयोः साधारण्यं यत्र कल्पितम् अस्ति यतः उपमा वर्तते। कल्पितम् एव यत्र अकल्पितम् एव साधारण्यं भवति तत्रैव उपमा यदि स्वीक्रियते तर्हि पाण्ड्योयमंसार्पितः कण्ठहारः इत्यादौ एवं बिंब प्रतिबिंब भावापन्न साधारण धर्म यत्र भवति यत्र धर्मस्य धर्मयोः भिन्नयोः अपि सादृश्यवशेन अभेदः कल्प्यते साधारण्यं यत्र कल्पितं भवति तत्र उपमायाः यत् लक्षणं विद्यानाथस्य वर्तते तस्य अव्याप्तिः भवति। एवं धर्मतः इति कथनस्य निराकरणम् अप्पै दीक्षितेन क्रियते। तत्र इदम् अयं प्रसङ्गः अग्रेपि चलिष्यति गमिष्यति। अद्य एतावदेव इति शम्।